प्रिय भक्तों, आज सोमवार है तो आज हम आपको भगवान शिव का एक ऐसा चमत्कारी मंत्र बताने जा रहे हैं जिस मंत्र के श्रवण मात्र से ही भक्तों को मनोवांछित फल की प्राप्ति होती है और उन्हें प्रसन्न करना भी बहुत आसान होता है। और आज सोमवार के दिन भगवान शिव के मंत्रों का जाप या सिर्फ श्रवण करने मात्र से ही घर में सुख शांति बनी रहती है और जिस भी भक्त पर भगवान शिव की कृपा हो जाए उसके जीवन से सभी कष्ट दूर हो जाते हैं और जीवन में सफलता मिलने लगती है। और धार्मिक मान्यता है कि सोमवार के दिन भगवान शिव की पूजा करने से विवाहित महिलाओं को सुख और सौभाग्य की प्राप्ति होती है, वही अविवाहित जातकों को शीघ्र शादी के योग बनते हैं। तो आइए भक्तों, भगवान शिव के इस दिव्य मंत्र का श्रवण कर लेते हैं। तो उसके लिए बस आपको इस मंत्र को अपने घर या दुकान पर मोबाइल फोन पर चला देना है और ध्यान रहे इस मंत्र को कम से कम 108 बार या पूरा ही सुने और अगर इससे भी ज्यादा कर सके तो दोबारा इस वीडियो को चला ले। वीडियो पसंद आए तो वीडियो को लाइक अवश्य करें और हमारे चैनल को सब्सक्राइब भी जरूर से कर ले। और हम आशा करेंगे कि इस मंत्र के प्रभाव से आपको शीघ्र ही लाभ होगा। और आप भी कमेंट में हर हर महादेव लिखना मत भूलना। और मंत्र इस प्रकार है। ओम श्रीं ह्रीं सह सह ह्रीं श्रीं शंकरशनाय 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 ओम श्रीं ह्रीं सह सह ह्रीं श्रीं शंकरशनाय
ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय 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 ॐ श्रीं ह्रीं सः सः ह्रीं
श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय
ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं
सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ श्रीं ह्रीं सः सः ह्रीं श्रीं
शंकर्षणाय ओम श्रीं ह्रीं सः सः ह्रीं श्रीं शंकर्षणाय ओम श्रीं ह्रीं सः सः ह्रीं श्रीं शंकर्षणाय ओम श्रीं ह्रीं सः सः ह्रीं श्रीं शंकर्षणाय ओम श्रीं ह्रीं सः सः ह्रीं श्रीं शंकर्षणाय ओम श्रीं ह्रीं सः सः ह्रीं श्रीं शंकर्षणाय ओम श्रीं ह्रीं सः सः ह्रीं श्रीं शंकर्षणाय ओम श्रीं ह्रीं सः सः ह्रीं श्रीं शंकर्षणाय ओम श्रीं ह्रीं सः सः ह्रीं श्रीं शंकर्षणाय ओम श्रीं ह्रीं सः सः ह्रीं श्रीं शंकर्षणाय ओम श्रीं ह्रीं सः सः ह्रीं श्रीं शंकर्षणाय ओम श्रीं ह्रीं सः सः ह्रीं श्रीं शंकर्षणाय ओम श्रीं ह्रीं सः सः ह्रीं श्रीं शंकर्षणाय ओम श्रीं ह्रीं सः सः ह्रीं श्रीं शंकर्षणाय ओम श्रीं ह्रीं सः सः ह्रीं श्रीं शंकर्षणाय ओम श्रीं ह्रीं सः सः ह्रीं श्रीं शंकर्षणाय ओम श्रीं ह्रीं सः सः ह्रीं श्रीं शंकर्षणाय ओम श्रीं ह्रीं सः सः ह्रीं श्रीं शंकर्षणाय ओम श्रीं ह्रीं सः सः ह्रीं श्रीं शंकर्षणाय ओम श्रीं ह्रीं सः सः ह्रीं श्रीं शंकर्षणाय ओम श्रीं ह्रीं सः सः ह्रीं श्रीं शंकर्षणाय ओम श्रीं ह्रीं सः सः ह्रीं श्रीं शंकर्षणाय ओम श्रीं ह्रीं सः सः ह्रीं श्रीं शंकर्षणाय ओम श्रीं ह्रीं सः सः ह्रीं श्रीं शंकर्षणाय ओम
श्रीं ह्रीं सः सः ह्रीं श्रीं शङ्कर्षणाय ॐ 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 श्रीं ह्रीं सः सः ह्रीं श्रीं
शंकर्षणाय ओम श्रीं ह्रीं सः सः ह्रीं श्रीं शंकर्षणाय ओम श्रीं ह्रीं सः सः ह्रीं श्रीं शंकर्षणाय ओम श्रीं ह्रीं सः सः ह्रीं श्रीं शंकर्षणाय ओम श्रीं ह्रीं सः सः ह्रीं श्रीं शंकर्षणाय ओम श्रीं ह्रीं सः सः ह्रीं श्रीं शंकर्षणाय